श्रीदुर्गादेव्यै नमः अथ एकादशोऽध्यायः अस्य ध्यानम् ॐ ब्लर्विदुतिबिन्दुकिरीटां तुङ्गकुचां नयनत्रयुक्तां स्मेरमुखी वरदाङ्गपूसा प्रीतिकरां प्रभजे भुवनेश्वरी ॐ ऋष्युर्वाचः देव्याहते तत्र महासुरेन्द्रे श्रेन्द्रासुरो पुरुगमास्ता कात्यायनीतुरुष्टुविरुष्टुलाभदा विकासित्राब्शे विकाशिताशे देवी हरे प्रसीद प्रसीदमातो जगदखिलस्य प्रसीदवेशेश्वरी पाहि विश्वं त्वमेश्वरी चराचरस्य आधारभूता जगत्स्वमेका महेश्वरूपेण यतस्थितासि आपं स्वरूपया सितये दाम्पत्या कृतसंलग्नवीर्ये त्वं वैष्णवीशक्तिरयन्तवीर्या विश्वस्वबीजं परमं सिमाया सम्मोहितं देवी समस्तमेतत् त्वं प्रसन्ना भविमुक्तिहेतुम् विद्या समस्तस्व देवा भेदा स्त्रियः समस्तस्वताः सकला जगत्स्तु त्वयैकता पूरितम्बै तत् का ते स्तुति स्वपरापरूपी सर्वभूत यदा देवी प्रदायनी त्वं स्तुतास्तुतैका वा भवन्तोपर्युक्तः सर्वस्वबुद्धिरूपेण जयनश्च हृदयसंस्थिते स्वर्गपवर्गदेवी नारायणि नमस्तु ते कलाकाष्ठीदिरूपेण परिणामं प्रदायनि विश्वोपयोशक्ते नारायणि नमस्तुते ते सर्वमङ्गलमाङ्गल्ये शिवे शर्वार्धसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमस्तु ते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनि गुणाश्रये गुणमये नारायणी नमस्तु ते शरणागत दीनार्थ परित्राणां परायणे सर्वस्याति हरि देवी नारायणी नमस्तु ते हंसयुक्तविमानस्थे ब्रह्मरूपेण धारिणि कौशाम्भः क्षारिकी देवि नारायणि नमस्तु ते त्रिशूलचन्द्रादिधरे महावृषभवाहिनि महेश्वरस्वरूपेण नारायणी नमस्तुते ते मयूरकुटिब्दे महाशक्तिधरे नधे कौमारिरूपसंस्थाने नरायणी नमस्तु ते शङ्खचक्रगदाशार्गा गृहीते परमायुधे प्रसीदा वैष्णवीस्वरूपेण नारायणी नमस्तुते गृहीतोग्रे महाचक्रे दंष्टोधिवसुन्धरे वाराहरूपिणि शिवे नारायणि नमस्तुते ते नृसिंहरूप्यग्रोणा हन्तु दैत्यो कृतोधमे त्रिलोक्यत्राणसहिते नारायणि नमस्तुते किरीटिनीमहाभद्रे सहस्रो नैनोज्ज्वले वृत्प्राहरे चन्द्रे नारायणि नमस्तुते शिवदूतेश्वरूपेण अतिदैत्या महाबले घोरूपे महारावे नारायणी नमस्तुते विभूषणे द्रंष्टदने शिरोमलाभूषणे मथने नारायणी लक्ष्मी लज्जे महाविद्ये श्राद्धे पृष्ठ स्वधे ध्रुवे महारात्रि महाविद्ये नारायणी नमस्तुते मेधे सरस्वतीवरे भूवे तीभवैताम त्वं ीदेशे नारायणी नमस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते दे। वैवैस्त्राही बै देवी दुर्गे देवी नमस्तुते दे। एतत् ते वदनं सौम्यं लोचनं त्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनी नमस्तुते ज्वाला कराल्य मृत्युग्या सेर असुर सूदनम त्रिशूलं पातुनो भीतीभ्य भद्रकाली नमस्तुते हिनस्तिम दत्त तेजान्सी स्वनेना पूर्य याजकता साघंट पातुनो देवी पापव्यम सुतानि व असुरासुर ग्या पंकज चरितस्ति पुरज्जलम सुभाद खड़गो भवंती चंडिके नात्मव्यम रोगानां शेषाम् पहंचितुष्टा रुष्टां तु कामा न सकला न भीष्टा त्वमं श्रुतानां न विपन्नराणां त्वमं श्रुता हर्षयतां प्रयन्ति एतत् ते कृतनं यत्कन्दनं त्वेधा धर्मद्विषं देवीमहासुराणां रूपैर्बहुधार्थमूर्तये कृतां विकेति तत्प्रकरोति कान्या विधासु सहस्रेषु विवेकदीपेषु वाक्येषु च कातुदन्या मम तगर्ते महांधकार विभ्रमते तदीव विश्व रक्षा योग गश्च विशाच नागा यो दस्यु बला दावा नथाधि त्र स्थितिपासी विश्व विशेष्वरी िपी विश्व विश्वात्म धारयसे विश्व विशेष्वा भवती विषाश्रयते भक्ति नम्रा देवी प्रसीद प्रसीदपरिपालनो भीति नित्यम्यथासुरवधादुदेवशः पापानि सर्वजगतां प्रसन्नं न्यासु उत्पातपाकजनिताश्चमहोपसर्गानां प्रणतानां प्रसीदं त्वं देवि विश्वातिहरणिं त्रिलोक्यवासिनमिण्डे लोकानां वर्दं भव देव्य ऊचुः वरदाहं सुरगणं वरं यनमिक्षकथां त्वं विडिद्वयं प्रयच्छामि जगतमुपकारकं देवाऊचुः सर्वबाधाप्रसन्नम् त्रिलुक्य सखिलेश्वरि एवमेव त्वकार्यासमदेवैर्विनाशिनि देव्यौचुः वैवशमन्मन्त्रे प्राप्तते अंष्टाविनस्तमे युगे शुम्भो निशुम्भश्च उत्पन्ने ते नन्दगोपगृहे जाता यशोदागर्भसम्भवा तदस्य नास्यामिन्धवाचलनिवासिनीं पुनर्प्राप्तरुद्रेण रूपेण पृथिवीतले अवर्तहीनस्तिं व्यप्रचिन्तानस्तु दानवानां भयक्षयन्तः शमतानुग्रामं व्यप्रचितानां रक्तदन्ता भविष्यन्ति दाढी में कुसुमोपमा ततो माम देवता स्वर्गे मृतलोके च मानवाह स्तवन्तयो वाहस्यन्ति सत्तं रक्तदन्तिकां भूवश्च सतवार्षिक्याम मनावृष्टस्यामनेविहिसी मुनीभिः संस्तुतो भूमौ संभविष्याय मोयो योनिजा तथा सतेन नित्राणां निरीक्ष्य अस्मिमे मुनीमे ये तो ती मनुजा सा छीमिति मा तत तो लोक आत्मेह सुद्भवे भरीष्यामी सुर साख्रवृष्टि प्राणारकेकंभरीद विख्याति तदायास्यांुवि त्रविष्यामी दुर्गमाख्यं महासुर दुर्गा देवीति विख्यात तन्मे नाम भविष्य पुनचाहम यदा भीमूप्त हिमाचले रक्षासी भक्षेस्मे मुनीणकारक तदा मुन सर्वस्तुतमूर्त देवी विख्या तन्मे नाम भविष्य यदा रूपक्य महाबाधा क्या तदाहं भ्रामरं रूपे कृत्या असखे सङ्खे षट्पदं त्रिलुक्यस्य हितार्थं वध्यस्यामि महासुरं भ्रामरीति च मालोकास्तास्त्युदुं सर्वत इदं यदा बयदा बाधा अधानो तथा भविष्यति तदा तदा तिविं करिष्यामि संरक्षयम् ओ श्रीमार्खण्डे पुराणे सार्वणि देवी महात्म्यम दिव्य बोलिए दुर्गा महारानी की जय माता राज राजेश्वरी महारानी की जय माता मातांदवासनी महारानी की जय मैया तेरी सदा जय हो जय हो जय हो मैया